स्तोत्रस्य श्रीललिता महात्रिपुरसुन्दरी करावलम्बनम् स्तोत्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीललिता महात्रिपुरसुन्दरी देवता ऐं बीजं हीरं शक्तिः श्रीं कीलकं मम सर्वकष्टनिवारणार्थं भक्तिवृद्ध्यर्थं श्रीललिता महात्रिपुरसुन्दरी प्रीत्यर्थं जपे विनियोगः त्रैलोक्यसुन्दरी मातः करुणामृतसागरी अनाथनाथे देवेशि करावलम्बनं कुरु श्रीविद्ये शिववामाङ्गी सर्वमङ्गलदायिनि भवसागरमग्नं मां करावलम्बनं कुरु कदम्बकाननावासे करवीरसुशोभिते ललिते जगतां मातः करावलम्बनं कुरु कामेश्वर प्राणनाथे कामकोटिनिवासिनि कामदुःखहरिदेवी करावलम्बनं कुरु राजराजेश्वरी श्रीमत्त्रिपुरे परमेश्वरी मूढबुद्धिं समुद्धर्य करावलम्बनं कुरु श्रीचक्रराजनिलये सर्वसिद्धिप्रदायिनि दीनदुःखप्रशामिनि करावलम्बनं कुरु सर्वज्ञे सर्वशक्तेशि सर्वानन्दमे शिवे अज्ञानतिमिरं हत्वा करावलम्बनं कुरु नित्यानन्दे निराधारे निर्गुणे गुणरूपिणि मायापाशविनिर्मुक्तं करावलम्बनं कुरु वेदे महाविद्ये मन्त्रतन्त्रस्वरूपिणि भक्तिहीनं कृपां कृत्वा करावलम्बनं कुरु रागद्वेषविनिर्मुक्ते सर्वभोगप्रदायिनि मनोविकारशामिनि करावलम्बनं कुरु शरणागतदीनार्तपरित्राणपरायणे मां रक्ष रक्ष देवेशि करावलम्बनं कुरु संसारार्णवमग्नं मां जन्ममृत्युभयाकुलम् उद्धर त्वं कृपासिन्धो करावलम्बनं कुरु भक्तवत्सल सौम्ये च सौन्दर्यलहरीमये चित्तशुद्धिं विधायाशु करावलम्बनं कुरु सर्वोपाधिविनिर्मुक्ते सदानन्दस्वरूपिणि त्वद्भक्तिं दृढतां नीत्वा करावलम्बनं कुरु ललिते महात्रिपुरे शिवशक्तिसमन्विते त्वमेव माता च पिता करावलम्बनं कुरु इदं स्तोत्रं महापुण्यं करावलम्बनात्मकं यः पठेत् भक्तिभावेन तस्य दुःखं न विद्यते सर्वरोगविनिर्मुक्तः सर्वसौभाग्यसंयुतः इहलोके सुखं भुक्त्वा अन्ते मोक्षं स गच्छति। श्रील
ललिता प्रसादेन सिद्ध्यन्ति सर्वकामनाः न संशयो न कर्तव्यो सत्यं सत्यं वदाम्यहम् इति श्रीचक्रनगरस्वामिनी ललिताकरावलम्बनस्तोत्रम् सम्पूर्णम्।